ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। तूने हमें उत्पन्न किया, पालन करे रहा है तो तुझसे ही पाते प्राण हम, दुखियों के कष्ट हरता है तो तेरा महान तेज है, छाया हुआ सभी स्थान। सृष्टि की वास्तव वास्तव में तो हो रहा है विद्यमान। तेरा ही धरते ध्यान हम, मांगते तेरी दया। ईश्वर हमारी बुद्धि को श्रेष्ठ मार्ग परिचला, दाता हमारी बुद्धि को वेद मार्ग परिचला। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। आचमन। ॐ अमृतोपस्तणमसि स्वाहा। ॐ अमृता पिधानमसि स्वाहा। ॐ सत्यं यशः श्रीर्मयि श्रेश्रयतां स्वाहा। ॐ वाङ्मा अश्यस्तु। ॐ नाशोर्मे प्राणोऽस्तु। ॐ अक्षुरमे चक्षुरस्तु। ॐ कर्णयोरमे श्रोत्रमस्तु। ॐ बहवोरमे बलमस्तु। ॐ उर्वोर्मा ओजोऽस्तु। ॐ अरिष्टानि मे अङ्गानि तनु स्तनमय मे सहे सन्तो। अथ ईश्वरे स्तुति प्रार्थनोपासना मन्त्रः। ॐ विश्वानि देव सवितदुरितानि पराशोव यदभद्रं तन्याशोव। तू सर्वेश सकल सुखदाता शुद्ध स्वरूप विधाता है, उसके कष्ट नष्ट हो जाते जो तेरे ढंग आता है। सारे दुर्गुण दुर्व्यसनों से हमको नाथ बचा लीजय, मंगल में गुण कर्म पदार्थ प्रेम सिंध हमको दीजय। ॐ हिरण्यगर्भः श्यामवर्तताग्रे भूतस्य जातः पतिरेक आसीत्, सदाधार पृथिवीं द्यामुतेमां कस्मै देवाय हविषा विधेम। तू है स्वयं प्रकाश सुचेतन सुख स्वरूप स्वत्राता है, सूर्य चंद्र लोकादिक को तू रचता और टिकाता है। पहले था अब भी तू ही है, घट घट में व्यापक स्वामी। योग भक्ति तपो द्वारा तुझको पावे हम अंतर्यामी। ॐ य आत्मदा बलदा यस्य विश्व उपासते प्रशेषं यस्य देवाः, यस्य छाया अमृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। तू ही आत्मज्ञान वाले दाता, श्रेयस बेज जन गाते हैं। तेरी चरण शरण में आकर भवसागर तर जाते हैं। तुझको ही जपना जीवन है, मरण तुझे बिसराने में। मेरी सारी शक्ति लगे प्रभु तुझसे लगन लगाने में। ओम यह प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। तूने अपनी अनुपम माया से जग ज्योति जगाई है। मनुज और पशुओं को रच कर निज महिमा प्रगटाई है। अपने ही सिंहासन पर श्रद्धा से तुझे बिठाते हैं। भक्ति भाव से भेंट लेकर तब चरणों में आते हैं। ॐ येन द्यौरुग्रा पृथिवी च दृढः येन स्वः स्तवितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। तारे रवि चंद्रादिक रच कर निज प्रकाश चमकाया है। धरणी को धारण कर तूने कौशल अलख लखाया है। तू ही विश्व विधाता पोषक, तेरा ही हम ध्यान धरें। शुद्ध भाव से भगवान तेरे भजनामृत का पान करें। ॐ प्रजापतेन त्वदेतानन्यो विश्वाज्जातानि परेता बभूव। यत्कामास्ते जुहुमस्तन्नो अस्तु वयं श्याम पतयोरयीणाम्। तुझसे भिन्न न कोई जग में, समय तू ही समाया है। जड़ चेतन सब तेरी रचना, तुझ में ही आश्रय पाया है। हे सर्वोपरि विभो विश्व का, तूने साज सजाया है। हे तुरहित अनुराग दीजिए, यही भक्ति को भाया है। ॐ शानो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा। यत्र देवः अमृतमान सानस्तृतीये धामन्न धैर्यन्त। तू गुरु है प्रजेश सवितु है, पाप पुण्य फल दाता है। तू ही सखा बंधु मम तू ही, तुझसे ही सब नाता है। भक्तों को इस भवम धन से तू ही मुक्त कराता है। तू है अज अद्वैत महाप्रभु, सर्वकाल का ज्ञाता है। ॐ अग्ने नय सुपथारायि अस्मान् विश्वानि देव वयुनान विद्वान्। यो योद्धोऽस्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम। तू है स्वयं प्रकाश रूप प्रभो, सबका सृजनहार तू ही। रसना निस दिन रटे तुम्ही को, मन में वसना सदा तुम्ही। अग अनर्थ से हमें बचाते रहना हरदम दया निधान। अपने भक्ति जनों को भगवन दीजय यही विशद वरदान, दीजय यही विशद वरदान। इति ईश्वरस्ति प्रार्थनोपासना मंत्र। 11 मंत्र ले लेना, 11 मंत्र स्वस्ति वाचन के। ॐ अग्निमीडे पुरोहितं यजस्वदेव मृत्वजं होतारं रत्नधातमम्। ॐ सनः पितेव सूनवे अग्ने सुपायनो भव स च स्वानः स्वस्तये। ॐ स्वस्ति नो मिमितामश्विना भगाः स्वस्ति देव्यादित्यर्नर्वणाः स्वस्ति पूषा अश्रुदधातु नः स्वस्ति द्यावा पृथिवी सुचेतुनः। ॐ स्वस्तये वायोमुपर्वामहि स्वामं स्वस्ति भुवनशयस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तया आदित्या सुभवन्तु नः। ॐ विश्वे देवानो अद्य स्वस्तये व्यासनरो वसुरग्निः स्वस्तये देव अन्तव्रीवः स्वस्तये स्वस्ति रुद्रापात्वं हसः। ॐ स्वस्ति मित्रवर्ण स्वस्ति पथ्यरेवती स्वस्ति नन्द्रचाग्निश्च स्वस्ति नो ते क्रधि। ॐ स्वस्ति पन्थामनुचरेम सूर्यचन्द्रमसाविव पुनरदताग्निता जानिता सङ्गमेमहि। ॐ ये देवानां यज्ञानां मनोर यजत्र अमृतार्तेज्यः तेनो रासन्तामुरुगाय मध्य यूयं पात स्वस्तवी सदा नः। ॐ येभ्यो माता मद्मत्पनवतेः पयाप्यूष्यं द्यौरतिरद्रिवरः उक्तुस्मान् विस्भ्रान्तस्वप्नसस्ताम् आदित्यम् अनुमदा स्वस्तये। ॐ निचक्षसो अनमिसन्तो अर्हण बृहद्देवासो अमृतत्वमानसो ज्योतिरत अहिमाय अनागसो दिवो वर्षमाणं वस्ते स्वस्तये। ॐ सम्राजो ये सुब्रतो यजमायोर्परहव्रतदृद्विचयं ताम् आविवास नमसा सुब्रेक् ब्रह्मो आत्यम् अतिं स्वस्तये। अथ अग्नाध्यानम्। ॐ भूर्भुवः स्वः। ॐ भूर्भुवः स्वद्यौरेव भूम्ना पृथिवी वरेम्णा तस्यास्ते पृथिवी देवयजनी प्रेष्ठे आग्ने मन्नादमन्नाद्यायादधे। ॐ उद्विद्यस्वाग्ने प्रतिजाग्रही त्वमिष्टापूर्ते संसृजेथामयं च अस्मिन् सदास्ते यद्योत्तरास्मिन् विश्वे देवाः यजमानश्च सीदत। अथ समिधाधानम्। ॐ अयं तयद्म आत्मा जातवेदस्तेनेदश्ववर्धस्व चेद्यवर्धय चास्मान् प्रजयः पशोभिः ब्रह्मवर्चसे नान्नं देन समिधय स्वाहा। इदम् अग्नये जातवेदसे इदं मम। ॐ समिधाग्निं दुवशद्घृतैर्बोधयतातिथिम् अस्मिन् हव्याजुहोतना। ॐ सुषमिद्याय शोचसे घृतं तीव्रं जुहोतना अग्नये जातवेदसे स्वाहा। इदम् अग्नये जातवेदसे इदं मम। ॐ तन्त्वा समदभरिङ्गिरो घृतेन वर्धयामसि बृहच्चोच्चायवेष्टाय स्वाहा। इदमग्नयङ्गिर्षेदं मम। अथ पंचघृताहुति मन्त्रः। ॐ अयं तयद्म आत्मा जातवेदस्ते नेदश्व वर्धस्व चेद्यवर्धया चास्मान् प्रजयः पशुभिः ब्रह्मवर्चसे नाम्नां देन समिधाय स्वाहा। इदं अग्नये जातवेदसे इदं मम। ॐ अयं तयद्म आत्मा जातवेदस्ते नेदश्व वर्धस्व चेद्यवर्धय चास्मान् प्रजयः पशुभिः ब्रह्मवर्चसे नाम्नां देन समिधाय स्वाहा। इदम् अग्नये जातवेदसे इदं। ॐ अयं तयद्म आत्मा जातवेदस्ते नेदश्व वर्धस्व चेद्यवर्धय चास्मान् प्रजयः पशुभिः ब्रह्मवर्चसे नाम्नां देन समिधाय स्वाहा। इदम् अग्नये जातवेदसे इदं मम। ॐ अयं तयद्म आत्मा जातवेदस्ते नेदश्व वर्धस्व चेद्यवर्धय चास्मान् प्रजायाः पार्श्वे ब्रह्मवर्चसे नानां देन समेधाय स्वाहा। इदं अग्नै जातवेदसे इदं मम। ॐ अयं तयद्मा आत्मा जातवेदस्ते नेदस्व वर्धस्व चेद्यवर्धाय चास्मान् प्रजायाः पार्श्वे ब्रह्मवर्चसे नानां देन समेधाय स्वाहा। इदमग्नै जातवेदसे इदं मम। अथ जलप्रसेचनम्। ॐ अदिते अनमनाय स्व। ॐ अनुमते अनमनाय स्व। ॐ सरस्वत्यै अनमनाय स्व। ॐ देवसवितः प्रसुवयाज्यं प्रसुवयाज्यपतिं भगाय दिव्यो गन्धर्वः केतपुः केतं नः पुनातो वाचस्पतिर्वाचं नः स्वदतु। अथ आधार वाज्य भगाहुति मंत्रः। ॐ आग्नाय स्वाहा। इदम् आग्नाय इदं मम। ॐ सोमाय स्वाहा। इदं सोमाय इदं। ॐ प्रजापतये स्वाहा। इदं प्रजापतये इदं मम। ॐ इन्द्राय स्वाहा। इदं इन्द्राय इदं मम। ॐ सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा। ॐ सूर्यो वार्चो ज्योतिर्वार्चः स्वाहा। ॐ ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ॐ सयोर्देवेन सवेत्रा सयोरोषसेन्द्रवत्याज्योषाण सूर्यवेत स्वाहा। ॐ अग्निर्ज्योति ज्योतिराग्निः स्वाहा। ॐ अग्निर्वार्चो ज्योतिर्वार्चः स्वाहा। ॐ स्वाहा। ॐ सयोर्देवेन सवित्रा सयोरात्रेन्द्रवत्याज्योषाण अग्निरवेत स्वाहा। ॐ भूराग्नये प्राणाय स्वाहा। इदमग्नये प्राणाय इदं मम। ॐ भुवर्वायवे अपानाय स्वाहा। इदं वायवे अपानाय इदं मम। ॐ स्वरादित्याय व्यानाय स्वाहा। इदमादित्याय व्यानाय इदं मम। ॐ भूर्भुवः स्वराग्ने वायवादितेभ्यः प्राणपानव्यानेभ्यः स्वाहा। इदमग्निवायवादितेभ्यः प्राणपानपनेभ्यः इदं मम। ॐ आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवः स्वरं स्वाहा। ॐ यां मेधां देवगणः पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु स्वाहा। ॐ विश्वानि देव सवितदुरितानि पराश्रुवा यदभद्रं तन्ने आश्रुवा स्वाहा। ॐ अग्ने नय सुपथारायि अस्मान् विश्वानि देव वयुनान विद्वान् युयोद्धोऽस्माज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योरमुच्यममृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योरमुच्यममृतात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योरमुच्यममृतात् स्वाहा। ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमानी द्विजानाम् आयो प्राणं प्रजां पशुं केतिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकं स्वाहा। ॐ अब्राह्मण ब्राह्मणो ब्रह्मवर्चसी जायताम् अराष्ट्रे राजन्या सुरसेभ्यो अदव्यादि महारथो जायताम् धोक्रे धेनुरभूडानडवानाशुः सप्ते पुरन्ध्रयो जशुरतेष्टः सवेयो युवा सजमानस्य वीरो जायताम् निकामे निकामे नः परजन्यो वर्षतो फलवत्यो नासदया पंचम तामयोगक्षेमो नः कल्पतां स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। घृत से आहुति लगाएंगे। ॐ अग्नाय स्वाहा। इदम् अग्नय इदं नमः। ॐ सोमाय स्वाहा। इदं सोमाय इदं नमः। ॐ प्रजापतये स्वाहा। इदं प्रजापतये इदं नमः। ॐ इन्द्राय स्वाहा। इदं इन्द्राय इदं नमः। ॐ भूराग्नये स्वाहा। इदमग्नये इदं नमः। ॐ भुवर्वायवे स्वाहा। इदं वायवे इदं नमः। ॐ स्वरादित्याय स्वाहा। इदमादित्याय इदं नमः। ॐ भूर्भुवः स्वराग्ने वायवादितेभ्यः स्वाहा। इदमग्ने वायवादितेभ्यः इदं नमः। स्वष्टिकृत मंत्र से आहुति लगाएंगे। ॐ यदस्य कर्मणो अत्यरेरचं योद्बानो नमिहाकरम् अग्निष्टतश्रेष्ठकदविद्यात सर्वं श्रेष्ठं सुहृतं करोतु मे। अग्नये श्रेष्ठकृते सहुतहुते सर्वप्राश्चिताहुतीनां कामानां समर्दयित्रे सर्वान्नः कामं समर्धय स्वाहा। इदमग्नये श्रेष्ठकृते इदं नमः। ॐ स्वाहा। इदं प्रजापते इदं नमः। अथ पवमानाहुति। ॐ भूर्भुवस्वः अग्न आयोंसि पवस आशुभोर्जमिषं च न अरे वाधश्वदोच्युनां स्वाहा। इदमग्नये पवमानाय इदं नमः। ॐ भूर्भुवस्वः अग्निर्षे पवमाना पञ्चजन्या पुरोहितः तमीमहे महागयं स्वाहा। इदमग्नये पवमानाय इदं नमः। ॐ भूर्भुवस्वः। अग्ने पवसु सुपा अस्मि वर्चः सुवीर्यं ददद्रयं मयि पोषं स्वाहा। इदमग्ने पमानाय इदं मम। ॐ भूर्भुवस्वः प्रजापतेन त्वदेतानन्यो विश्वाजातानि परिता बभूव। यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरैडां स्वाहा। इदं प्रजापतेदन्न मम। अथ अष्टज्याहुति मन्त्रः। ॐ त्वं नो अग्ने वृणस्व विद्वान् देवसहेडो यव्याशिष्टः ज्येष्ठो वहन्तमः सोऽसुचानो विश्वादेशंसि ममोग्धस्मात् स्वाहा। इदमग्निभ्यामिदन्न मम। ॐ स्वत्वं नो अग्निमवभूति नेदिष्टो अस्य उत्सो व्यष्टो अभ्यक्षणो वणं रराडो। ॐ इमं मे वृणस्तुतिः मद्य च मृडया त्वां वस्युराचके स्वाहा। इदं वृणाय इदन्न मम। ॐ तत्त्वयामि ब्रह्मणा वन्दमानस्ता सहस्ते यजमानो हविर्भिः अहिडमानो वरुणेह बोधुर्संसमान आयोः प्रमोषिः स्वाहा। इदं वरुणाय इदन्न मम। ॐ एते शतं वृणे सहस्रं यज्ञः पासा विदतामहन्तः ते वृणो अद्य सवितोत विश्वरविश्वे मुञ्चन्तु मर्दः स्वर्गः स्वाहा। इदं वृणाय सवित्र विष्णवे विश्वदेवमृद्भ्यः इदन्न मम। ॐ अयश्चाग्ने अस्य न विशस्तपश्च सत्त्वमित्तमयासि यानो यज्ञं वहसया यानो देहि भेषजं स्वाहा। इदमग्ने अयसे इदन्न मम। ॐ उदोत्तमं वर्णपाशमस्मदवाददं मध्यमं छथाय अथ भयमादुत्तर्वते तव नागसो अरितैः श्यामाय स्वाहा। इदं वर्णाय इदतै च इदन्न मम। ॐ भवतन्नः समनसौ सचेतसा वरे वसौ मा यज्ञं हिंसिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यानः स्वाहा। इदं जातवेदोभ्यामिदन्न मम। पूर्णाहुति। हाँ, 3 बार गायत्री मंत्र, उसके बाद पूर्णाहुति। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ सर्वं मयि पूर्णं स्वाहा। ॐ सर्वं मयि पूर्णं स्वाहा। ॐ सर्वं मयि पूर्णं स्वाहा। ॐ वसु पवित्रमसि सहधारं वसु पवित्रमसि सहस्रधारं देवस्त्वा सविता पुनातो वसु पवित्रे सधारेण सुभवा कामधोच्चः। तेजो असि तेजोमय देहे। ॐ वीर्यमसि वीर्यमय देहे। ॐ बलम् असि बलं मे देहि। ॐ ओजो असि ओजो मे देहि। ॐ मन्युरसि मन्यु मे देहि। ॐ सहो असि सहो मे देहि। यजरूप प्रभो हमारे भाव उज्ज्वल कीजिए। छोड़ देवे छल कपट को मानसिक बल दीजिए। वेद की बोले रे चाहे सत्य को धारण करे। हर समय हम अग्नि सारे सुख सागर। अश्वमेधादिके रचावे यज परोपकार को धर्म मर्यादा चला कर लाभ देशं नित्य श्रद्धा भक्ति से यज्ञ हम करते रहे रोग पीड़ित विश्व के संताप सब हर भावना मिट जाय मन से पाप अत्याचार की कामनाएं पूर्ण होवे यज्ञ से नर लाभकारी हो हवन हरे प्राणधारी के लिए वायु जल सर्वत्र हो शुभ गंध को धा स्वार्थ भाव मिटे हमारा प्रेम पथ विस्तार हो इदं नमं का सार्थक प्रत्येक में व्यव हाथ जोड़ झुकाय मस्तक वंदना हम करे रहे नाथ करुणा रूप करुणाय की सब पूजनीय प्रभु हमारे भाव उज्ज्वल कीजिए छोड़ देवे छल कपट को मानसिक बल दीजिए प्रभु आत्मिक बल दीजिए। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। सबका भला करो भगवान, सब पर दया करो दयावान, सब पर कृपा करो कृपावान, सबका सब विध हो। हे ईश सब सुखी हो कोई न हो दुखारी, सब हो निरोग भगवान धन धान्य के भंडारी। सब भद्र भाव देखें सन्मार्ग के पथिक हो, दुखिया न कोई होवे सृष्टि में प्राणधारी। त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। अस्तु मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मामृतं गमय। स्वामी जी से आशीर्वचन। ओम ओम त्वमहीन पिता वसो त्वं माता सत्क्रतो बभूयथा अधाते सुननीमहे। ओम यथेमां वाचं कल्याणी मावधानी जनेभ्य ब्रह्मराजन्नाभ्यां क्षत्रियण च स्वय च चारणाय च। ये सच्चिदानंद स्वरूप निराकार सर्वशक्तिमान न्यायकारी दयालु अजन्म अनंत निर्विकार अनादि अनुपम सर्वाधार सर्वेश्वर सर्वरक्षक प्रभुदेव प्रातःकाल सुंदर वेला में इस रविवार के दिवस सत्संग करते हुए अग्निहोत्र करते हुए समझजन और ये समस्त यजमान बारंबार आपके लिए एक प्रार्थना करते हैं, कामना करते हैं, प्रभु आपसे याचना करते हैं और ये समझजन आपको बारंबार करबद्ध होकर के नमन करते हुए नमस्कार करते हैं। प्रभु नमस्कार, बारंबार नमस्कार स्वीकार हो, हर दृष्टिकोण से स्वीकार हो, सरल भाव और सरल हृदय की भावना को स्वीकार करें दयालु, बारंबार स्वीकार करें। सबका जीवन स्वस्थ निरोग रहे निरंतर, सबका जीवन स्वस्थ निरोग रहे निरंतर, सबके जीवन में दीर्घमान बने, सब ज्ञानवान विद्या व्यक्ति धर्मात्मा बने, परोपकारी बने, निरंतर ऊर्जावान बने सब जीवन, सभी जन निरंतर ऊर्जावान हो। स्वस्थ के साथ सुंदर जीवन जी सकें। आध्यात्मिक दृष्टि को अपनाते आध्यात्मिक गुणों को जीवन में धारण करते हुए प्रभुदेव सुमार्ग पर चलते हुए, श्रेष्ठ मार्ग पर चलते हुए इस जीवन को निरंतर सफलता की ओर अग्रसर रखें। दयालु अपने जीवन को सब निरंतर अग्रसर रखें श्रेष्ठ कार्यों में। सभी को शक्ति दो, सभी को भक्ति दो, सभी को ज्ञान दो, सभी को अपनी सन्निध्यता की पात्रता प्रदान करो। दयालु प्रभुदेव आपसे कृपा करते हैं, आप सबके ऊपर अपनी दया रखते हैं, सभी की अपने अपने आंचल में रखते हैं, अपने निकट रखते हैं। दयालु शक्ति देते हैं, भक्ति देते हैं, ज्ञान देते हैं, विवेक देते हैं, सत प्रेरणा के लिए, सत्कार्यों कार्यों के लिए प्रेरणा भी देते हो। समस्त जनों की आत्मा में, सभी जनों की आत्मा में आप भी प्रेरित करते हो। आप प्रेरणा देना दयालु, सबके जीवन में प्रेरणा दो, सबको शक्ति दो, निर्भयता दो। किसी के जीवन में भय न हो, किसी के जीवन में दुर्बलता कमजोरी ना आवे, किसी के जीवन में बीमारी सीमारी जीवन में प्रवेश न करे, दुर्भावना भी जीवन में न हो। निरंतर प्रभुदेव सात्विक भावनाएं, सात्विक जीवन, सात्विक विचार, सात्विक हृदय, सात्विक जिंदगी सभी की हो, सात्विक आहार व्यवहार हो, ताकि जीवन में सुख संपदा की प्राप्ति मिले, सभी का जीवन में शांति की भाव मिले, सभी के जीवन में उल्लास और उमंगों के साथ जीवन हम समझ जी सकें। प्रभुदेव वो मेरी प्रार्थना है। प्रभुदेव आपसे वो आराधना करते हैं, वो स्तुति गान गाते हैं कि ऐसा सुंदर सबका जीवन हो, वाणी में मिठास हो, हृदय विशाल हो और दृष्टि में प्यार हो। प्रभुदेव सबका दृष्टि में प्यार हो, मधुर भाषी बने, सब मधुर भाषी बने। दयालु ये मेरा प्रार्थना है, ये हमारी आराधना है, ये स्तुति है कि सबके जीवन में आनंद की वर्षा हो, सबके जीवन में सुखों का विलासा हो, सुखों की वर्षा हो। दयालु ज्ञान मान मिले, सबके कारोबार में तरक्की हो, उन्नति हो, सब विशाल हो, हृदय वाले हों, सब धन धान्य से हो, परोपकार में सबका जीवन हो, सभी का जीवन परोपकार से युक्त हो। प्रभुदेव ऐसे जीवन हो कि सबके जीवन में आध्यात्मिक शक्ति के द्वारा उन्नति हो, उन्नति हो। प्रभुदेव बारंबार महान जीवन बने, सबका महान जीवन बने, निरंतर बने। प्रभुदेव निरंतर बने, निरंतर जीवन महान बने की भावना रखे, ज्ञानमान बने, अध्ययनशील हो, सत्संगी हो, ये सभी गुण जीवन के अंदर आ जाए। यही मेरी प्रार्थना है और यही आराधना है, स्तुति है। प्रभुदेव इस प्रातःकालीन सुंदर वेला में अग्नि को साक्षी मान करके और हमारी प्रार्थना को प्रभु आप स्वीकार करें, स्वीकार करें और इन समस्त जनों का बेड़ा पार करें। ओम शांति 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 ओम। लो जी उठा लो अगली। ओम ओम। मेरा आर्य समाज के मंत्री नत्थू सिंह आर्य जी से आग्रह रहेगा मंच पर अपना आसन ग्रहण करने का कष्ट करें। प्रातः काल की शुभ बेला में संसार का श्रेष्ठतम कर्म वैदिक अग्निहोत्र आचार्य सुमेश कुमार शास्त्री जी के ब्रह्मत में विधि विधान से संपन्न हुआ। मुख्य यजमान आर्य समाज के यशस्वी मंत्री नत्थू सिंह आर्य जी रहे। शेष यजवेदी पर शिष्ट एवं विशिष्ट आर्यजन उपस्थित रहे। आज के रविवारीय साप्ताहिक सत्संग में उपस्थित आर्यजनों का मैं हार्दिक स्वागत अभिनंदन करता हूँ। महर्षि दयानंद द्वारा रचित अमर ग्रंथ सत्यार्थ प्रकाश के वाचन के लिए आमंत्रित कर रहा हूँ। बड़े दिनों बाद उपस्थित हुए हैं हमारे गुरुजी प्रोफेसर अनिल रायपुरिया जी। महर्षि दयानंद द्वारा रचित अमर ग्रंथ सत्यार्थ प्रकाश का वाचन करने की कृपा करें। ओम। नोपेक्षेत शम्यपि राजा साहसिक नरम वाग दुष्टा तस्करा चैव दंडेनैव च हिंसत साहस्य नरा कर्ता विक्षे पापकृतम साहसे वर्तमानंतु योमश्यति पार्थिवः सा विनाशः ब्रजयाशु दिवेशं चाधिक्यच्छति न मित्र कारणा त्राजा विपुलादा धनागमात् समुद्र सृजेत साहसिका सर्वभूत भया भवान गुरुं वा बालवृद्ध्यो वा ब्रह्मणां वा बहुश्रुतम् आततायन् मायतं हृन् या देवा विचार्यन् नात्यावति वदे दोषो हन्तुर्भवन्ति कश्यन्तन् प्रकाशन वा प्रकाशम वा मनु स्तन मन्यु मृच्छति यस्य स्त्रीन पुरे नास्ति नान्या स्त्रीज्ञो न दुष्टवकः न साहसी दिक् दंड धनो सा राजा शुक्रलोक भाववाक। चोर जिस प्रकार जिस जिस अंग से मनुष्य में विरुद्ध चेष्टा करता है उस अंग को सब मनुष्यों की शिक्षा के लिए राजा हरण अथवा छेदन कर दे, चाहे पिता, आचार्य, मित्र, स्त्री, पुत्र और पुरोहित क्यों ना हो। जो स्वधर्म में स्थित नहीं रहता वह राजा का अदंडनीय नहीं होता। अर्थात जब राजा न्यायासन पर बैठकर न्याय करे तब किसी का पक्षपात न करे, किंतु यथोचित दंड देवे। जिस अपराध में साधारण मनुष्य पर एक पैसा दंड हो उसी अपराध में राजा को सहस्र पैसा दंड होवे। अर्थात साधारण मनुष्य से राजा को सहस्र गुना दंड होना चाहिए। मंत्री अर्थात राजा के दीवान को 800 गुना, उससे न्यून को 700 गुना और उससे भी न्यून को 600 गुना। इस प्रकार उत्तर उत्तर अर्थात जो एक छोटे से छोटा भृत्य अर्थात चपरासी है उसको 8 गुने दंड से कम न होना चाहिए, क्योंकि यदि प्रजा पुरुषों से राजपुरुषों को अधिक दंड न होवे तो राजपुरुष प्रजा पुरुषों का नाश कर देवें। जैसे सिंह अधिक और बकरी थोड़े दंड से ही वश में आ जाते हैं, इस प्रकार इसलिए राजा से लेकर छोटे से छोटे भृत्य पर्यंत राजा पुरुषों को अपराध में प्रजा पुरुषों से अधिक दंड होना चाहिए। वैसे ही जो कुछ विवेकी हों कर चोरी करें, उस शूद्र को चोरी से 8 गुना, वैश्य को 16 गुना, क्षत्रिय को 32 गुना और ब्राह्मण को 64 गुना व 100 गुना अर्थात 128 गुना दंड होना चाहिए। अर्थात जिसका जितना ज्ञान, जिसकी जितनी प्रतिष्ठा अधिक हो, उसको अपराध में उतना ही अधिक दंड होना चाहिए। राजा के अधिकारी धर्म और ऐश्वर्य की इच्छा करने वाला राजा बलात्कार काम करने वाले डाकुओं को दंड देने में एक क्षण की भी देरी न करे। साहसिक पुरुष का लक्षण जो दुष्ट वचन बोलने, चोरी करने बिना अपराध से दंड देने वाले से भी साहस बलात्कार काम करने वाला है, वह अतीव पापी दुष्ट है। जो राजा साहस में वर्तमान पुरुष को न दंड देकर सहन करता है, वह राजा शीघ्र ही नाश को प्राप्त होता है और राजा में द्वेष उठता है। न मित्रता न पुष्कल धन की प्राप्ति से भी राजा सब प्राणियों को दुख देने वाले साहसिक मनुष्यों को बंधन छेदन किए बिना कभी न छोड़े, चाहे गुरु हो, चाहे पुत्रादि बालक हो, चाहे पिता आदि वृद्ध, चाहे ब्राह्मण, चाहे बहुत शास्त्रों का श्रोता ही क्यों न हो। जो धर्म को छोड़कर अधर्म में वर्तमान दूसरों को बिना अपराध मारने वाला है, उनको बिना विचारे मार डालना अर्थात मार के पश्चात विचार करना चाहिए। ओम। आर्य समाज के नियम दोहराएंगे। आर्य समाज का पहला नियम, आर्य समाज का पहला नियम, सब सत्य विद्या और जो पदार्थ विद्या से जाने जाते हैं उन सब का आदि मूल परमेश्वर है। दूसरा नियम, ईश्वर सच्चिदानंद स्वरूप, निराकार, सर्वशक्तिमान, न्यायकारी, दयालु, अजन्मा, अनंत, निर्विकार, अनादि, अनुपम, सर्वधार, सर्वेश्वर, सर्वव्यापक, सर्वंतर्यामी, अजर, अमर, अभय, नित्य, पवित्र और सृष्टि करता है, उसी की उपासना करनी योग्य है। वेद सब सत्य विद्याओं का पुस्तक है। वेद का पढ़ना पढ़ाना और सुनना सुनाना सब आर्यों का परम धर्म है। चौथा नियम, सत्य के ग्रहण करने और असत्य के छोड़ने में सर्वदा उद्यत रहना चाहिए। पांचवा नियम, सब काम धर्मानुसार अर्थात सत्य और असत्य को विचार करके करने चाहिए। छठा नियम, संसार का उपकार करना इस समाज का मुख्य उद्देश्य है, अर्थात शारीरिक, आत्मिक और सामाजिक उन्नति करना। सातवां नियम, सबसे प्रीतिपूर्वक धर्मानुसार यथा योग्य वर्तना चाहिए। आठवां नियम, अविद्या का नाश और विद्या की वृद्धि करनी चाहिए। नौवां नियम, प्रत्येक को अपनी ही उन्नति में संतुष्ट नहीं रहना चाहिए, किंतु सबकी उन्नति में ही अपनी उन्नति समझनी चाहिए। 10वां नियम, सब मनुष्य को सामाजिक सर्वहितकारी नियम पालने में परतंत्र रहना चाहिए और प्रत्येक हितकारी नियम में सब स्वतंत्र रहे। नमस्ते। संगठन सूक्त। ॐ सं समिधुवसे वृष्णग्ने विश्वनर्यया इलस्पदे समिधसे सनो वसून्यभरा। हे प्रभु, तुम शक्तिशाली हो, बनाते सृष्टि को, वेद सब गाते तुम्हें हैं, कीजिए धन वृष्टि को। ॐ सं गच्छ्वधं संवध्वं संवो मनांसि जानतां देवा भागं यथा पूर्वे संजनाना उपासते। प्रेम से मिलकर चलो, बोलो सभी ज्ञानी बनो, पूर्वजों की भांति तुम कर्तव्य के मानी बनो। ॐ समानो मंत्रा समिति समानी समानं मनः स चित्त मेषां समानं मंत्र मंत्रमये व समानेन वो हविषा जुहोमि। हों विचार समान सबके, चित्त मन सब एक हों, ज्ञान देता हूँ बराबर, भोग्य पा सब नेक हों। ॐ समानी व अकूति समाना हृदयानि वा समानमस्तु वो मनो यथा वा सुसहासति। हों सभी के दिल तथा संकल्प अविरोधी सदा, मन भरे हों जिससे जिससे बढ़े सुख संपदा, मन भरे हों प्रेम से जिससे बढ़े सुख संपदा। ओम। शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवः शान्तिर्ब्रह्म शान्तिः सर्वं शान्ति शान्तिरेव शान्ति सामः शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। जो बोले सो अभय। मर्यादा पुरुषोत्तम श्री रामचंद्र महाराज की, योगीराज श्री कृष्ण चंद्र महाराज की, ऋषभ देव दयानंद महाराज की, देश के अमर शहीदों की, धर्म की, अधर्म का, प्राणियों में विश्व का, वेद की ज्योति, गुरुकुल परंपरा, ओम का झंडा किरणवंतो, ओम की ध्वनि। ओम। वैदिक अभिवादन सभी को सादर नमस्ते जी। ओम।